भगवन् देवदेवेश कृपया त्वं जगत्प्रभो वंशाख्यं कवचं ब्रूहि मह्यं शिष्याय ते नघ यस्य प्रभावाद्देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणुपुत्र प्रवक्ष्यामि वंशाख्यं कवचं शुभं सन्तानवृद्धिः पठनात् गर्भरक्षा सदा नृणाम् वन्ध्या विलभते पुत्रं काकवन्ध्या सुतैर्युता मृतवत्सा सुपुत्रा स्यात् स्रवद्गर्भा स्थिरप्रजा अपुष्पा पुष्पिणी यस्य धारणाच्च सुखप्रसूः कन्या प्रजापुत्रिणी स्यादेतत्स्तोत्रप्रभावतः भूतप्रेतादिजा बाधा या बाधा कुलदोषजा ग्रहबाधा देवबाधा बाधा शत्रुकृता च या भस्मी भवन्ति सर्वास्ताः कवचस्य प्रभावतः सर्वे रोगा विनश्यन्ति सर्वे बालग्रहाश्च ये पूर्वे रक्षतु वाराही चाग्नेय्यां चाम्बिका स्वयं दक्षिणे चण्डिका रक्षेन्नैरृते शववाहिनी वाराही पश्चिमे रक्षेद्वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेदीशाने सिंहवाहिनी ऊर्ध्वे दुशारदा रक्षेदथो रक्षतु पार्वती शाकम्भरी शिरो रक्षेन्मुखं रक्षतु भैरवी कण्ठं रक्षतु चामुण्डा हृदयं रक्षतात् शिवा ईशानी च भुजौ रक्षेत् कुक्षिं नाभिं च कालिका अपर्णाह्युदरं रक्षेत् कटिं वस्तिं शिवप्रिया ऊरू रक्षतु कौमारी जया जानुद्वयं तथा गुल्भौ पादौ सदा रक्षेत् ब्रह्माणी परमेश्वरी सर्वाङ्गानि सदा रक्षेत् दुर्गा दुर्गतिनाशिनी नमो देव्यै महादेव्यै दुर्गायै सततं नमः पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व मे। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्त्यै दुर्गायै नमः। ॐ ह्रीं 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 दुर्गे दुर्गतिनाशिनी सन्तानसौख्यं देहि देहि वन्ध्यत्वं मृतवत्सत्वं च हर हर गर्भरक्षां कुरु कुरु सकलां बाधां कुलजां बाह्यजां कृतामकृतां च नाशय नाशय सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। अनेन कवचेनाङ्गं सप्तवाराभिमन्त्रितम् ऋतुस्नाता जलं पीत्वा भवेद् गर्भवती ध्रुवम् गर्भपातभये पीत्वा दृढगर्भा प्रजायते अनेन कवचेनाधमार्जिताया निशागमे सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः अनेन कवचेनेह ग्रथितं रक्तदोरकम् कटिदेशे धारयन्ती सुपुत्रसुखभागिनी असूदपुत्रमिन्द्राणि जयन्तं यत्प्रभावतः गुरूपदिष्टं वंशाख्यं तदिदं कवचं सखे गुह्यात् गुह्यतरं चेदं न प्रकाश्यं हि सर्वतः धारणात् पठनात् यस्य वंशच्छेदो न जायते। भगवन् देवदेवेश कृपया त्वं जगत्प्रभो वंशाख्यं कवचं ब्रूहि मह्यं शिष्याय ते नघ यस्य प्रभावाद्देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणुपुत्र प्रवक्ष्यामि वंशाख्यं कवचं शुभं सन्तानवृद्धिः पठनात् गर्भरक्षा सदा नृणाम् वन्ध्या विलभते पुत्रं काकवन्ध्या सुतैर्युता मृतवत्सा सुपुत्रा स्यात् स्रवद्गर्भा स्थिरप्रजा अपुष्पा पुष्पिणी यस्य धारणाच्च सुखप्रसूः कन्या प्रजापुत्रिणी स्यादेतत्स्तोत्रप्रभावतः भूतप्रेतादिजा बाधा या बाधा कुलदोषजा ग्रहबाधा देवबाधा बाधा शत्रुकृता च या भस्मी भवन्ति सर्वास्ताः कवचस्य प्रभावतः सर्वे रोगा विनश्यन्ति सर्वे बालग्रहाश्च ये पूर्वे रक्षतु वाराही चाग्नेय्यां चाम्बिका स्वयं दक्षिणे चण्डिका रक्षेन्नैरृते शववाहिनी वाराही पश्चिमे रक्षेद्वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेदीशाने सिंहवाहिनी ऊर्ध्वे दुशारदा रक्षेदथो रक्षतु पार्वती शाकम्भरी शिरो रक्षेन्मुखं रक्षतु भैरवी कण्ठं रक्षतु चामुण्डा हृदयं रक्षतात् शिवा ईशानी च भुजौ रक्षेत् कुक्षिं नाभिं च कालिका अपर्णाह्युदरं रक्षेत् कटिं वस्तिं शिवप्रिया ऊरू रक्षतु कौमारी जया जानुद्वयं तथा गुल्भौ पादौ सदा रक्षेत् ब्रह्माणी परमेश्वरी सर्वाङ्गानि सदा रक्षेत् दुर्गा दुर्गतिनाशिनी नमो देव्यै महादेव्यै दुर्गायै सततं नमः पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व मे।
ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्त्यै दुर्गायै नमः। ॐ ह्रीं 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 दुर्गे दुर्गतिनाशिनी सन्तानसौख्यं देहि देहि वन्ध्यत्वं मृतवत्सत्वं च हर हर गर्भरक्षां कुरु कुरु सकलां बाधां कुलजां बाह्यजां कृतामकृतां च नाशय नाशय सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। अनेन कवचेनाङ्गं सप्तवाराभिमन्त्रितम् ऋतुस्नाता जलं पीत्वा भवेद् गर्भवती ध्रुवम् गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाधमार्जिताया निशागमे सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः। अनेन कवचेनेह ग्रथितं रक्तदोरकम् कटिदेशे धारयन्ती सुपुत्रसुखभागिनी असूदपुत्रमिन्द्राणि जयन्तं यत्प्रभावतः गुरूपदिष्टं वंशाख्यं तदिदं कवचं सखे गुह्यात् गुह्यतरं चेदं न प्रकाश्यं हि सर्वतः धारणात् पठनाद् यस्य वंशच्छेदो न जायते।